गुरुश्च शुक्रः शनिराहुकेतवा सर्वे ग्रहा शान्तिकरा भवन्तु। सूर्यादि नवग्रहमण्डलदेवताभ्यो स्वाहा, अधिदेवताभ्यो स्वाहा, प्रत्यधिदेवताभ्यो स्वाहा, गणेशसहित पञ्चलोकपालेभ्यो स्वाहा, इन्द्रसहितदिक्पालाय स्वाहा, स्वधा सहित समस्त पितृगणेभ्यो स्वाहा, सूर्यसहित नवग्रहमण्डलदेवताभ्यो स्वाहा, ब्रह्मा विष्णु रुद्रेभ्यो नमः स्वाहा। एक घुमा के डालो चारों तरफ से अच्छे से। ॐ हलिं मङ्गलामुखे सदृष्टानां वाचं मुखं फलं स्तम्भै जिह्वां किलै हलिं ॐ स्वाहा। ॐ हलिं मङ्गलामुखे सदृष्टानां वाचं मुखं फलं स्तम्भै जिह्वां किलै हलिं ॐ फट् स्वाहा। ॐ हलिं मङ्गलामुखे सदृष्टानां वाचं मुखं फलं स्तम्भै जिह्वां किलै हलिं ॐ फट् स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ग्लौं ग्लौं ग्लीं यूं शां ज्वलै ज्वलै दुर्जर भजल भज ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वाला हं सं लं तं फट् स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ग्लौं ग्लौं ग्लीं यूं शां ज्वलै ज्वलै दुर्जर भजल भजल ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वाला हं सं लं तं फट् स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ग्लौं ग्लौं ग्लीं यूं शां ज्वलै ज्वलै दुर्जर भजल भजल ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वाला हं सं लं तं फट् स्वाहा। खाली दे दो आते। ॐ हं ॐ सं हं भूं सं त्रिं यामि दोनों आते हुए। स्वाहा। ॐ हं सं भूं सं त्रिं यामि स्वाहा। ॐ हं सं भूं सं त्रिं यामि स्वाहा। ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिराम श्रीरामं भूयो भूयो नमाम्यहं राम रामाय स्वाहा। रामभद्राय स्वाहा। बाबा विभूतिनाथाय स्वाहा। देव प्रतिमा बाबा पृथ्वीनाथाय स्वाहा। सद्गुरुदेवाश्रम झालिधाम महाराजाय स्वाहा। समस्त देवी देवताभ्यो स्वाहा। समस्त ग्राम देवताभ्यो स्वाहा। समस्त वासुदेवताभ्यो स्वाहा। समस्त तीर्थ देवताभ्यो स्वाहा। देवी माधवाय स्वाहा। लेटे हुए हनुमान जी महाराजाय स्वाहा। तीर्थराज प्रयागाय स्वाहा। त्रिवेणीधाम्नि स्वाहा। गंगा स्वाहा। ॐ वराहापीडं नटकर्णयोर्कर्णिकारं सवासा कनकंसं वैजयन्तीं च मालां रन्ध्राभेरुरभ्रया पूर्णयन् वृन्दारण्यं सुकृणं कृति कृष्णाय वासुदेवाय परमात्मने क्लेशनाथाय गोविन्दाय नमो नमः। श्री नन्दगोपालाय स्वाहा। नन्दकुमाराय स्वाहा। बालगोपालाय स्वाहा। ॐ कृष्णाय वासुदेवाय हरे परमात्मने क्लेशनाथाय गोविन्दाय नमो नमः। राधा माधवाय स्वाहा। अभी एक आहुति, सात सात आहुतियां हैं, पूर्ण आहुति है, सबको देना है। ओम श्रीमन महागणाधिपतये स्वाहा। स्वाहा। जरा जोर से बोलो माता जी, लोग दही खा के आए हो मेरे लिए क्या है? ओम श्रीमन महागणाधिपतये स्वाहा। ये बात। लक्ष्मी नारायणाभ्याम स्वाहा। उमामहेश्वराभ्याम स्वाहा। वाणी हिरण्यगर्भाभ्याम स्वाहा। शुचिपुरन्दराभ्याम स्वाहा। माता पितृभूतकमलेभ्यः स्वाहा। विष्णुदेवताभ्यो स्वाहा। कुलदेवताभ्यो स्वाहा। रामदेवताभ्यो स्वाहा। वासुदेवताभ्यो स्वाहा। सर्वेभ्यो देवेभ्यो स्वाहा। सर्वेभ्यो ब्राह्मणेभ्यो स्वाहा। सर्वे आचार्यगणेभ्यो स्वाहा। समस्त भक्तेभ्यो स्वाहा। समस्त सुमुनिभ्यः स्वाहा। समस्त वनस्पति प्रकृतिभ्यः स्वाहा। समस्त देवी देवताभ्यः स्वाहा। अखिल मंडल अखिल भूमंडल मध्ये विराजमान समस्त जीवधारी शरीरेभ्यः स्वाहा। अस्य परिवारस्य समस्त पितृभ्यः स्वाहा। चलिए भैया, खड़े हो जाओ अपने स्थान पे। नारियल लेकर के खड़े हो नारियल जाओ। ले लो और बीच में थोड़ा जगह बना के वहीं रखना है। बीच में जगह बना लीजिए, बीच में जगह बना। खड़े हो जाओ, खड़े हो जाओ। बीच में जगह। आप लोग खड़े हो जाओ। सब लोग खड़े हो जाओ अपने स्थान एक बार पे। और बोलना पड़ेगा तो। कोई भी सागर जो है बीच में नहीं डालेगा जहाँ।